नमस्ते श्री गुरुभ्यो नमः। श्री दुर्गा सप्तशतीय द्वितीयोऽध्यायः। अतः मध्यमचरित्रम्। अस्य श्री मध्यमचरित्रस्य विष्णुर्ऋषिः श्री महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ध्यानम्। ओम अक्षस्रक्परशुं गदेषु कुलिशं पद्मं दनः कुण्डिकां दण्डं शक्तिमसीं च चर्म जलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। द्वितीयोऽध्यायः। महिषासुरसैन्यवधः। ॐ ह्रीं ऋषिरुवाच देवासुरमबोध्युद्धं पूर्णमब्दशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्धरे तत्रासुरैर्महावीर्यैः देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भोन्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशाः कथयामासुः देवाभिभवविस्तरं सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना ततद्वः कथितं सर्वम् अमरारि विचेष्टितं शरणं च प्रपन्नास्मो वदस्तस्य विचिन्त्यतां हितं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदना ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजः तच्छैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभुन्नारि व्याप्तलोकत्रयं त्विषा यदभूच्छाम्भवं तेजः तेनाजायत तन्मुखं यां येन चाभवं केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्गतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ता सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जग्ने तथा पावक तेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशि समुद्भवां तां विलोक्यमुदं प्रापुः अमरा महिषार्दिताः ततो देवा ददुस्तस्यै स्वानि स्वान्यायुधानि च शूलं शूलाद्विनिष्कृष्य ददौ तस्य पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः शङ्खं च वर्णशक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिपः ददौ तस्य सहस्राक्षो घण्टामैरावतागजात् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालाश्च दत्तवान् खड्गं तस्यै चर्म च निर्मलं क्षीरोदश्चामलं हारम् अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमुलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ता स्वङ्गुलीषु च
विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् आम्लनपङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः चेचष्ट सर्वनागेशो महामणिविभूषितं नागहारं तदौ तस्यै दत्ते यः पृथिवीमिवाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्वहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुः सकलालोकाः समुद्राश्च च कंपिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामुचुः सिंहवाहिनीं तुष्टुहुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धा कीलसैन्यास्ते समुत्तस्तुरुदायुधाः आह किमेतदिति क्रोधात् आभाष्यामहिषासुरः अभ्यधावत तं शब्दम् अशैरसुरसैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादक्रान्त्यानतभुवं किरीटोल्किताम्बरां क्षोभिताशेषपातालां धनुर्ज्यानिस्वनेन तां द्विषो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्राणैर्बहुधा मुक्तैः हादीपितदिगन्तरं महिषासुरसेनानिः चिक्षुराख्यो महासुरः युयुधे चामरश्चानैः चतुरङ्गबलान्वितः रथानामयुतैः षड्भिः उदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैः असिलोमा महासुरः अयुतानां च तैः षड्भिः भाष्कलो युयुधे रणे गजवाजिसहस्रौघैः अनेकैरुग्रदर्शनः वृतो रथानां कोट्या च युद्धे तन्मिन्न युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभोन्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसुलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुःशक्तिः केचित् पाशांस्तथा परे देवीं खड्गपरार्हैस्तु ते तं हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैवा प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि शेश्वरी सोऽपि क्रुद्धाधुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वन्येष्व्यहुताशनः निःश्वासान्मुमुचेयांश्च युध्यमाना रणेऽम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिः भिन्दिपालासि पट्टिशैः नाशायन्तो सुरगणान् देवी शक्त्युक्तबृंहिताः आवादयन्तपटहान् गणाशङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान्
घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत्। केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते। वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरशरौघेण कृत्तास्केचिद्रणाजिरे शैनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्छिन्नाः छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः विच्छिन्नजङ्घा स्वपरे पेतुरुह्व्यां महासुराः एकबाह्वाक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुयुर्देव्या गृहीत परमायुधाः न ऋतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशक्तृष्टिपाणयः तिष्ठ तिष्ठेति भाषान्तो देवी मन्ये महासुराः पातितैरथनागाश्वैः असुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्र भुत्सः महारणः शोणितौघा महानद्यः सद्यस्तत्र विशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्ये क्षयं यथावह्निः शृणदारुमहाचयं स च सिंहो महानादम् उत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणाम् असूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं तथासुरैः यतैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवी महात्म्ये महिषासुरसैन्यवधो नाम 2. अध्यायः।